ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणे समासस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चविंशे पाठे तत्र सर्वादौ वयं सूत्रं पठितवन्तः बहोर्नैवदुत्तरपदभूम्नि इति। उत्तरपदार्थबहुत्ववाचिनः बहोः परस्य पदस्य नयः परस्य इव नयः परस्य इव स्वरः स्यात् इत्युक्तम्। बहुव्रीहिकः बहुमित्रकः इति उदाहरणद्वयं दृष्टं। ततः उत्तरपदेति किं बहुषु मानः अस्य इति बहुमानः इति प्रत्युदाहरणं च दृष्टं। ततः न गुणादयो वयवाः इति अग्रिमं सूत्रं पठितम्। अवयववाचिनो बहोः परे गुणादयः नान्तोदात्ताः बहुव्रीहौ इति सूत्रस्य अर्थः दृष्टः। बहुगुणारज्जुः बह्वक्षरं पदं बह्वध्यायः इमानि उदाहरणानि दृष्टानि। ततः बह्वादिराकृतिगणः इत्युक्तम्। अवयवाः किं बहुगुणो द्विजः अध्ययनश्रुतसदाचारादयो गुणाः। ततः उपसर्गात् स्वाङ्गं ध्रुवमपर्षु इति अग्रिमं सूत्रं पठितम्। स्वाङ्गं प्रति क्रियायोगाभावादुपसर्गग्रहणं प्राद्युपलक्षणं। प्रादेः उत्तरं ध्रुवं स्वाङ्गवाचि परशुवर्जितम् अन्तोदात्तं स्यात् बहुव्रीहौ इति सूत्रस्य अर्थः दृष्टः। प्रादेरुत्तरं ध्रुवं स्वाङ्गवाचि परशुवर्जितम् अन्तोदात्तं स्यात् बहुव्रीहौ इति। अस्य उदाहरणानि दृष्टानि। प्रपृष्ठः प्रललाटः ध्रुवमेकरूपं नाम ध्रुवमित्यस्य सूत्रे एकरूपमित्यर्थः भवति इति भावः। उपसर्गात् किं दर्शनीयपृष्ठः स्वाङ्गं किं प्रशाखो वृक्षः ध्रुवं किम् उद्बाहुः अपरशु किं विपर्शुः इमानि प्रत्युदाहरणानि च दृष्टानि। ततः वनं समासे इति सूत्रं पठितम्। समासशास्त्रे उपसर्गादुत्तरपदं वनम् अन्तोदात्तं भवति इति अर्थः सूत्रस्य दृष्टः। तस्यै दिने प्रवणे इति उदाहरणं दृष्टम्। ततः सूत्रं पठितम् अन्तः अस्मात् परं वनम् अन्तोदात्तम् अन्तर्वणो देशः अनुपसर्गार्थमिदं सूत्रमारब्धमिति। ततः सूत्रं पठितम् अन्तश्च उपसर्गादन्तःशब्दोऽन्तोदात्तः इति सूत्रस्य अर्थः पठितः। पर्यन्तः समन्तः इति उदाहरणद्वयं पठितम्। ततः ननिविभ्याम् इति सूत्रं पठितम्। तत्र निविभ्याम् उत्तरः अन्तःशब्दः नान्तोदात्तः इति अर्थः पठितः। ण्यन्तः व्यन्तः अन्तोदात्तः न भवति, परन्तु अत्र पूर्वपदप्रकृतिस्वर एव भवति। पूर्वपदप्रकृतिस्वरे यणि च कृते उदात्तस्वरितयोर्यणः इत्यादिना स्वरितत्वं भवति इति अपि विचारितम्। ततः परेरभितो भाविमण्डलम् इति सूत्रं पठितम्। अस्य अर्थः दृष्टः। परेः परम् अभितः उभयतः भावः यस्य अस्ति तत् कूलादिमण्डलं चान्तोदात्तं परिकूलं परिमण्डलम् इति उदाहरणद्वयं पठितं। ततः सूत्रं पठितं प्रादस्वाङ्गं समुज्ञायाम्
अस्य अर्थः दृष्टः। प्रात् उत्तरम् अस्वाङ्गवाचि संज्ञायाम् अन्तोदात्तं स्यात् इति। प्रगृहम् अस्वाङ्गं किं प्रपदं। ततः सूत्रं पठितं। निरुदकादीनि च अन्तोदात्तानि, नाम निरुदकादिगणे पठितानि शब्दस्वरूपाणि अन्तोदात्तभूतानि भवन्ति। निरुदकं निरुपलम् इति उदाहरणद्वयं तत्र पठितं। ततः अभेर्मुखम् इति अग्रिमं सूत्रं पठितम्। अस्य अर्थः दृष्टः। अभेरुत्तरपदं मुखम् अन्तोदात्तं स्यात्। अभिमुखम् इति उदाहरणं तत्र भवति। उपसर्गात् स्वाङ्गम् इति सिद्धे बहुव्रीह्यर्थम् अध्रुवार्थम् अस्वाङ्गार्थं चेदं किम् अभेर्मुखम् इति। अभिमुखाशाला इति च यथा सिद्ध्येत तथा। अपाच्च इति पठितम्। अस्य अर्थः दृष्टः। अपादुत्तरं मुखम् अन्तोदात्तं स्यात् समासे इति। अपमुखम् इत्येव तत्र उदाहरणं साधितं। योगविभागस्तूत्तरार्थः इति तत्र एकमेव सूत्रं न कृतम्। अप इत्यस्य एव अग्रे अनुवर्तनाय अत्र योगविभागः कृतः इति भावः। इति इमानि सूत्राणि पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तत्र उपसर्गात् स्वाङ्गमितीति मुखं स्वाङ्गमिति तु न भवति। नाव्ययदिकशब्द इति निषेधात्। अपाच्च अपादुत्तरं मुखम् अन्तोदात्तं स्यात् समासे। अपमुखमिति प्रादिसमासे बहुव्रीहौ च पूर्वपदप्रकृतिस्वरे प्राप्ते मुखं वर्जयित्वा इति अव्ययीभावेऽपि परिप्रत्युपापा वर्जमाना होरात्रा वैवेषु इति प्राप्ते अयमारम्भः। उत्तरार्थ इति। उत्तरत्र अपादित्यस्यैव अनुवृत्तिर्यथा स्यात् अभेर्मा भूत् इति। एतावत् पर्यन्तः च व्याख्याभागः गते पाठे अस्माभिः पठितः। अयमस्मत्क्रमे 25तमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे 26 पाठः समासस्वरप्रकरणस्यास्य आरब्धः भवति। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। स्फिगपूत इति उक्त्वा मूले समग्रं सूत्रं पश्यामश्चेत् सूत्रं भवत्येवं। स्फिगपूतवीणाञ्जोद्भकुक्षिसीरनाम च इति भवति सूत्रम्। व्याख्याता कथयति। नामग्रहणम् अस्तु। व्याख्यातुः विवरणं पश्चात् पश्यामः। आदौ पदपरिचयम् अत्र प्राप्नुमः। अत्र स्फिगपूतवीणाञ्जोद्भकुक्षिसीरनाम इति प्रथमविभक्तेः एकवचनान्तं प्रथमं पदं भवति। समाहारद्वन्द्वः अत्र वक्ष्यते। च इति तु अव्ययं भवति। तत्र स्फिगश्च पूतश्च वीणा च अञ्जश्च अध्वा च कुक्षी च सीरनाम च नाम च एतेषाम् अष्टानां समाहारद्वन्द्वः अत्र भवति। सीरस्य नाम सीरनाम षष्ठी तत्पुरुषः तत्र अवगन्तव्यः। अपाच्च इत्यतः अपातु इत्यनुवर्तते। उपसर्गाद्ध्रुवमपर्षु इत्यतः उपसर्गादित्यनुवर्तते। अन्तः इति अधिकारः अस्ति एव। उत्तरपदादिः इत्यतः उत्तरपदस्येत्यनुवर्तते। अपि च तत्र आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते। मूले सूत्रार्थः उक्तः। अपादिनामानि अन्तोदात्तानि अपात् इमानि अन्तोदात्तानि। नाम अप इत्येतस्मात् स्फिगादीनि यदि परतः भवन्ति तर्हि तेषाम् अन्तोदात्तत्वं भवति इति भावः। व्याख्याता कथयति। नामग्रहणं सीरेणैव सम्बध्यते। एवं खलु। सीरनाम इत्यत्र न स्फिगादिभिः स्फिगपूतकुक्षीणां पृथग्ग्रहणादिति हरदत्तः। तेन स्फिगपूतकुक्षयः पर्यायाः इति निश्चीयते। एवं खलु इति अस्ति। तर्हि
नाम इदानीं स्फिगपूतकुक्षयः एते पर्यायः नाम तत्र पर्यायत्वेन सन्ति इति निश्चीयते। अस्तु, उदाहरणानि दृष्ट्वा विषयः इतोपि स्फुटः भविष्यति। अपस्फिगम्, अपपूतम्, अपवीणम् इत्यस्ति। इति अप इति शब्दात् परतः स्फिग, पूत, वीण, वीणा इति अस्ति। अव्ययीभावादिकं यदि क्रियते तर्हि तत्र गोस्त्रियोरुपसर्जनस्य इति उपसर्जनह्रस्वः तत्र अवगन्तव्यः भवति। तत्र अपगतः स्फिगम् इत्येवं रीत्या अत्र समासः तत्र तत्पुरुषः कर्तुं शक्यः। स्फिगपूतवीणाञ्जोध्वकुक्षि सीरनामनाम च प्रकृतसूत्रेण अत्र उत्तरपदान्तोदात्तता भवति। गकारात् परतः अकारः उदात्तः भवति, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। एवमेव अपगतः पूतम् इत्यत्रापि प्रकृतसूत्रेण उत्तरपदान्तोदात्तता भवति, अतः अपपूतम् इति सिद्ध्यति। नाम अत्र तकारात् परतः अकारः उदात्तः भवति, अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च भवति। अपवीणम्, अपगता वीणा यस्य इति बहुव्रीहिः वा अन्यो वा समासः द्रष्टुं शक्यः। प्रकृतसूत्रेण उत्तरपदान्तोदात्तता भवति। णकारात् परतः अकारः उदात्तः भवति, अनुदात्तं पदमेकवर्जम् इत्यनेन ततः शेषनिघातः भवति। अञ्जस् द्वितीयशब्दः वर्तते, नैव स्फिगपूतवीणा, वीणा यदनन्तरम् अञ्जस् इति अस्ति खलु, अपाञ्जः इति उदाह्रियते। अप इति पूर्वपदं भवति, अञ्जस् इति उत्तरपदं भवति। समासविधानात् परम् अपाञ्जः इति शब्दः यः सिद्धः भवति तत्र जकारात् परतः यः अकारः सः उदात्तः भवति, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। अध्वन् इत्यस्य उदाहरणमुच्यते अपाध्वा। अप तु सर्वत्र पूर्वपदत्वेन अपेक्षितमेव। अपगतः अध्वा यस्य, अपगतः अध्वानम् इति वा। अतः तत्र एवं खलु, नाम उत्तरपदान्तोदात्ततैव भवति। अपाध्वा, वकारात् परतः आकारः उदात्तः, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च भवति। अत्र किमुच्यते, व्याख्याता कथयति उपसर्गादध्वन इत्यस्याभावः, मूले कथयति उपसर्गादध्वनः इत्यस्याभावे इदं समासान्तः अयं विषयः पूर्वं पठितः खलु। समासान्तेषु विचारितमिदं सूत्रं। प्रगतः अध्वानं, प्राध्वो रथः इति तत्र उदाहरणं साधितमासीत्। व्याख्याता तत्र मूले किम् उच्यते, उपसर्गादध्वनः इत्यस्य अभावे इदं, नाम यदा समासान्तः अच् न भवति। एतदेव च ज्ञापकं समासान्ता नित्यत्वे, समासान्तानाम् अनित्यत्वे इदमेव ज्ञापकं भवति। व्याख्याता कथयति उपसर्गादध्वनः इदं समासान्ताच् प्रत्ययविधायकं तदभावे, तस्मिन् सति अच् प्रत्ययस्य चित्वादेव सिद्धम्। एवं खलु, तथा चेत् चित्वादेव खलु सिद्धं भवति वा न वा। कथयति ननु उपसर्गादध्वनः इत्यनेन नित्यः अच् विधीयते, तत् कथम् उक्तम् इत्यस्य अभावः, तत् कथम् उक्तम् इत्यस्य अभाव इति इत्यत आह एतदेव च ज्ञापकं। यदि हि नित्यः समासान्तः स्यात् अध्वग्रहणम् इह अनर्थकं स्यात्। अच् प्रत्ययस्य चित्वात् अन्तोदात्तस्य सिद्धत्वात्। एवं खलु, अच् चित् अस्ति, अतः चितः इत्यनेन अन्तोदात्तता लभ्यते एव,
लभ्यते तर्हि प्रकृते अध्वग्रहणं कुतः? अतः प्रकृते अध्वग्रहणं ज्ञापयति समासान्ताः अनित्याः इति। अतः समासानाम् अनित्यत्वकथनाय इदम् उत्तमं ज्ञापकमेकं लब्धं। यद्यपि एतादृशानि अन्यानि अपि ज्ञापकानि तत्र तत्र अस्माभिः पठितानि इति अहं स्मरन्नस्मि बहु नाम। ततः अन्यानि अपि उदाहरणानि सन्ति। व्याख्याता अग्रे इतोपि कथयति कृतं तु अध्वग्रहणं ज्ञापयति समासान्ताः अनित्याः इति बहु नाम। अग्रे इमानि अन्यानि अपि उदाहरणानि सन्ति खलु। कुक्षिशब्दे परतः अपकुक्षिः, एवं खलु। सीरनाम इत्येतस्य उदाहरणानि उच्यन्ते इति भावः। सीरशब्दस्य अर्थः भवति हलः। नाम कृषेः तत्र उपयोगाय भवति हलः यः, तस्य पर्यायवाचिशब्दानाम् अत्र ग्रहणं क्रियते। अतः अपगतः सीरः यस्मात् अपसीरम्, अपहलं नाम ग्रहणसामर्थ्यात् तत्पर्यायवाचिनः अपि ग्रहणमत्र भवति इति भावः। नाम नाम इत्येतस्मिन् परतः उदाह्रियते। किं नाम इत्यत्र मकारः हल्भूतः नास्ति मूले, सः नाम अजन्तता तस्य पदस्य द्रष्टव्यः। तत्र नाम नामन् इति यद्यपि मूलशब्दः भवति, अपनाम नाम नामन् इति शब्दे परतः अप एतस्मात् नामन् इति शब्दे परतः अपि उत्तरपदान्तोदात्तता भवति। एवञ्च क्रमशः अपकुक्षि इत्यत्र क्षि इत्यत्र विद्यमानः इकारः सीर नैव, अपसीरम् इत्यत्र र इत्यत्र विद्यमानः अकारः, अपहलम् इत्यत्र ल इत्यत्र विद्यमानः अकारः, अपनाम इत्यत्र म इत्यत्र विद्यमानः च अकारः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः अत्र भवति। सम्यक्। अग्रे कथयति व्याख्याता अग्रिमपङ्क्तिं प्रति इङ्गितं करोति। स्फिगपूतकुक्षिग्रहणमिति मूले उक्तं खलु। स्फिगपूतकुक्षिग्रहणम् अबहुव्रीह्यर्थम् अध्रुवार्थम् अस्वाङ्गार्थं च कथयति। यदा ह्येतानि स्वाङ्गवाचीनि ध्रुवाणि च भवन्ति बहुव्रीहिश्च समासः तदा उपसर्गात् स्वाङ्गं ध्रुवमपर्षु इत्येव सिद्धम् इति भावः। अतः अस्य सूत्रस्य प्रयोजनं नितान्तं वर्तते इति अत्र ग्रन्थकर्त्रा मूले एव उक्तं। समीचीनम् इत्यस्ति विषयः। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति अधेः। मूले पश्यामश्चेत् सूत्रं भवति एवम् अधेरुपरिस्थम् इति। तत्र अधेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। उपरिस्थम् इति च प्रथमाविभक्तेः एकवचनान्तं पदं भवति। तत्र उपरि तिष्ठति इति उपरिस्थः तम् उपरिस्थम् अथवा उपरि तिष्ठति इति तत् उपरिस्थम् इति। तत्र उपसर्गात् स्वाङ्गं ध्रुवमपर्षु इत्यतः उपसर्गात् इत्यनुवर्तते। अन्तः इति अधिकारः अस्ति एव। उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते। आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते। सम्यक्। कः सूत्रस्य अर्थः? व्याख्याता कथयति पश्यन्तु। अधेः उत्तरं परिस्थवाचि अन्तोदात्तं स्यात्। पूर्वपदमत्र अधीत्येव अपेक्षितम्। उत्तरतः अत्र उपरिस्थवाचकं भवेत्। उपरि तिष्ठति इति उपरिस्थं, सुपिस्थः इति कः नाम उपरिस्थ इत्यत्र सुपिस्थ इत्यनेन कप्रत्ययः भवति इति भावः। तदेतद्दर्शयति दन्तस्योपरीति मूले द्रष्टव्यम्। आदौ मूले प्रथमम् उदाहरणं दत्तं किम् अध्यारूढो दन्तः अधिदन्तः इति। नाम दन्तस्य उपरि जातः दन्तः। बहूनां भवन्ति खलु दन्तः आदौ एकः उत्पन्नः भवति, तस्य उपरि पुनः एकः दन्तः जातः भवति। अतः तादृश
उपरिस्थवाचि अत्र अन्तोदात्तत्वं भजते। अतः अधिदन्त इत्यत्र दन्त इत्यत्र यः तकारात् परतः अकारः सः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः अत्र भवति इति भावः। उपरिस्थं किम् अधिकरणम्, अत्र करणशब्दः उपरिस्थवाचकः नास्ति इति कृत्वा प्रकृते नाम उत्तरपदान्तोदात्तता न भवति, परन्तु पूर्वपदप्रकृतिस्वरः एव भवति इति चिन्तयामः। व्याख्याता किं कथयति पश्यामः। तदेतद्दर्शयति दन्तस्य उपरि इति अधिकरणमिति अधिक्रियते अस्मिन्निति अधिकरणं नैतद् उपरिस्थवाचि किन्तु अधस्थवाचि इति समानम् एकमेव पदम्। अत्र कृदुत्तरपदप्रकृतिस्वरेण आकारः उदात्तः इति, स्वरेण अकारः उदात्तः क्व अधिकरण इत्यत्र। एवं खलु, नाम गतिकारकोपपदात् कृत् इत्यनेन कृदन्तस्य प्रकृतिस्वरविधानं भवति इति भावः। सम्यक् इति अस्ति अत्र विशेषः। अग्रिमस्य सूत्रस्य उदाहरणे चर्चां कुर्वन्नस्ति व्याख्याता। वयं तु तावत् मूले सूत्रम् आदौ पठामः, तस्य अर्थं पश्यामः, ततः उदाहरणं प्रति अपि आगच्छामः। अनोरप्रधानकनीयसी इति अस्ति अग्रिमं सूत्रम्। तत्र अनोः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अप्रधानकनीयसी इति प्रथमा विभक्तेः द्विवचनान्तं भवति। प्रकृते उपसर्गात् स्वाङ्गं ध्रुवमपर्शु इत्यस्मात् उपसर्गात् इत्यनुवर्तते। सम्यक्। ततः आम् अन्यच्च उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते। अन्तः इति अधिकारः अत्र सम्बध्यते। आदिरुदात्तः इत्यतः उदात्तः इति च लभ्यते। सूत्रार्थः द्रष्टव्यः। मूले अनोः परमप्रधानवाचि नाम एतद् मूले नाम पदच्छेदः कथम्? अनोः अप्रधानकनीयसी इति खलु। प्रधानञ्च न प्रधानम् अप्रधानञ्च कनीयश्च कनीयसी इति इतरेतर योगद्वन्द्वः भवति। किमुच्यते मूले? अनोः परमप्रधानवाचि तथा न अनोः परम् अप्रधानवाचि एवं तत्र पदच्छेदः ज्ञेयः। अनोः परं प्रधानवाचि कनीयश्च अन्तोदात्तं भवति इति। तत्र उदाहरणं पश्यामः। अनुगतः ज्येष्ठः अनुज्येष्ठः। व्याख्याता कथयति अनुज्येष्ठ इति उत्तरपदार्थस्य अप्राधान्यं दर्शयति। तत्र पूर्वपदार्थप्रधानः प्रादिसमासोऽयमिति। एवं खलु। अनुगतः ज्येष्ठः अनुज्येष्ठः प्रादिसमासः अस्ति। तर्हि प्रकृते मूले उक्तं खलु पूर्वपदार्थप्रधानः प्रादिसमासः नाम उत्तरस्य अत्र अप्राधान्यं वर्तते। अनु इत्येतस्य एव प्राधान्यं वर्तते इति भावः। अतः प्रकृते उत्तरपदान्तोदात्तता भवति। प्रधान इत्यत्र विद्यमानः यः नैव अनुज्येष्ठ इत्यत्र विद्यमानः ष्ठ इत्यत्र यः अकारः सः उदात्तः भवति। अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। अनुदात्ताः अन्ये स्वराः तत्र सम्पद्यन्ते। सम्यक्। ततः अग्रे अनुगतः कनीयान् अनुकनीयान् इति अस्ति। उत्तरपदार्थप्रधानः अयं वर्तते। अनुगतः कनीयान् अनुकनीयान् कथयति। व्याख्याता कथयति
प्रधानार्थञ्च कनीयो ग्रहणमिति मूले उक्तं खलु। उत्तरपदार्थप्रधानः प्रधानार्थञ्च कनीयो ग्रहणं, कनीयसः ग्रहणं प्रधानार्थं वर्तते। अतः प्रकृते अनुगतः कनीयान् इत्यत्र प्रधानत्वं भवति इति भावः। नाम यदि अत्र प्रधानः नाम उत्तरपदार्थः प्रधानः यदि न स्यात्, तस्यापि अप्राधान्यमेव स्यात्, तर्हि तु अप्रधानग्रहणेनैव सिद्धः भवति स्म खलु विषयः। तदेव कथयति व्याख्याता, अन्यत्र अप्रधानग्रहणेनैव सिद्धत्वात् अनुगतः चेष्टः इति विग्रहविशेषेण प्रधानवाचित्वं ज्येष्ठशब्दस्य दर्शयति। पुरुष इति मूले कोक्तम्, एतद् अग्रिमसूत्रस्य विषयः आरब्धः इतः। कुतः अनुगतः ज्येष्ठः इत्यतः। तर्हि उदाहरणद्वयं यद् अत्र चर्चितं खलु, किम् अनुज्येष्ठः अनुगतः ज्येष्ठः अनुज्येष्ठः अनुगतः कनीयान् अनुकनीयान्, अत्र वस्तुतः विग्रहे वैचित्र्यं न दृश्यते, एवं खलु। अतएव तत्र उच्यते खलु प्रायेण प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः। अतः सर्वथा तथा न, क्वचित् पूर्वपदार्थप्रधानता अपि भवति इति, एवं खलु। अतः प्रकृते पूर्वपदार्थप्रधानः प्रादिसमासः इति तु अनुगतः इत्यत्र, उत्तरपदार्थप्रधानः प्रादिसमासः अनुकनीयान् इत्यत्र। तदर्थमेव च कनीयो ग्रहणं कृतं वर्तते इति च अवगन्तव्यं। कनीयसः ग्रहणं कनीयो ग्रहणं, कनीयस् इति मूलशब्दः भवति इति चापि वयं जानीमः। प्रत्युदाहरणमत्र एकं वर्तते खलु, अप्रेति किम् अनुगतः ज्येष्ठः अनुज्येष्ठः प्रधानकनीयसि इति अप्रधानकनीयसि इति खलु उच्यते। अतः प्रकृते अत्र अप्रधानवाचकत्वं ज्येष्ठशब्दस्य नास्ति, न च कनीयोन्तत्वं च वर्तते। अतः प्रकृते समासान्तोदात्तस्वरता न भवति, परन्तु पूर्वप्रकृतिस्वरः एव अत्र भवति। अधि उपसर्गाश्चाभिवर्चम्। अतः तस्य अनु इत्येतस्य आद्युदात्तता एव भवति, ततः शेषनिघातः, ततः स्वरितत्वं, ततः च एकश्रुतिः अत्र द्रष्टव्या इति चिन्तयामः। अग्रे व्याख्याता कथयति अग्रिमसूत्रं प्रति, अनुगतः ज्येष्ठः इति विग्रहविशेषेण प्रधानवाचित्वं ज्येष्ठशब्दस्य दर्शयति। पुरुष इति चेत् तत् अग्रिमं सूत्रमेव अस्ति खलु, अन्वादिष्ट इति सूत्रम् आरभामहे। अग्रिमं सूत्रं वर्तते पुरुषश्चान्वादिष्टः इति अस्ति। पुरुषः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति, च इति अव्ययपदं भवति, अन्वादिष्टः इति प्रथमाविभक्तेः एकवचनान्तं भवति। अनोरप्रधानकनीयसि इत्यतः अनोः इत्यनुवर्तते। उपसर्गात् स्वाङ्गं ध्रुवमपर्शु इत्यतः उपसर्गात् इत्यनुवर्तते। ततः क्षन्तव्यः, तत्र उत्तरपदादिः इत्यतः उत्तरपदस्य इति अनुवर्तते। अन्तः इति अधिकारः तु अत्र सम्बध्यते एव, आदिरुदात्तः इत्यतः उदात्तः इत्यपि लभ्यते। सम्यक् सूत्रस्य अर्थः द्रष्टव्यः। अनोः परः अन्वादिष्टवाची पुरुषः अन्तोदात्तः भवति। अन्वादिष्टः पुरुषः अनुपुरुषः, अनु पश्चात् आदिष्टः कथितः यः सः अन्वादिष्टः भवति। कस्मिंश्चित् कथिते यः अन्यः कथ्यते सः अन्वादिष्टः इत्यर्थः। अतः एतादृशः पुरुषशब्दः अन्तोदात्ततां प्राप्नोति। एवञ्च अनुपुरुषः इत्यत्र तद् उत्तरपदान्तोदात्तता भवति। ष इत्यत्र विद्यमानः अकारः उदात्तः भवति, ततः तत्र अनुदात्तं पदमेकवर्जम् इत्यनेन
शेषनिघातः च भवति इति भावः। एवं खलु इति अत्र अस्ति विशेषः। अन्वादिष्टः किम् अनुगतः पुरुषः अनुपुरुषः। सम्यक्। अत्र अन्वादिष्टता नास्ति इति कृत्वा उत्तरपदान्तोदात्तता न भवति, परन्तु पूर्वपदप्रकृतिस्वरः एव भवति। उपसर्गाश्चाभिवर्जमित्यनेन तस्य अनु इत्येतस्य तत्र अनु इत्येतस्य आद्युदात्तता एव भवति इति भावः। तत् फिट्सूत्रं खलु उपसर्गाश्चाभिवर्जम् इति। अभिवर्जं ये उपसर्गाः वर्तन्ते ते आद्युदात्ताः भवन्ति, अतः अत्रापि आद्युदात्तत्वेन पूर्वपदप्रकृतिस्वरः भवति, ततः शेषनिघातादिकं भवति। एवं खलु अधुना सा पङ्क्तिः या पङ्क्तिः व्याख्यात्र आरब्धा आसीत् खलु, किं नाम अनुगतः ज्येष्ठः इति विग्रहविशेषेण प्रधानवाचित्वं ज्येष्ठशब्दस्य दर्शयति। अत्र ईषत् पाठभेदः द्रष्टव्यः। आम् अग्रिमसूत्रेण अस्याः पङ्क्तेः सम्बन्धः नास्ति, मया पाठभेदः दृष्टः। दर्शयति एतदनन्तरं पूर्णविरामः एव तत्र युज्यते। एवं खलु अनुगतः ज्येष्ठः इति विग्रहविशेषेण प्रधानवाचित्वं ज्येष्ठशब्दस्य दर्शयति। क्व यत्र यत् पूर्वम् अस्माभिः तत्र प्रत्युदाहरणं दृष्टम्। एवं खलु अप्रेति किम् अनुगतः ज्येष्ठः अनुज्येष्ठः इति तत्रत्यः सः विषयः। पुरुषश्चान्वादिष्टः इति तु विषयः भिन्नः आरब्धः एव अस्ति। अस्तु, पुरुषश्चान्वादिष्टः इत्यत्रस्थोपि इत्यत्र विद्यमानः अपि विशेषः अस्माभिः दृष्टः एव। अग्रिमं सूत्रम् अधुना वयं पठामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते अतेरकृत्पदे। एवं खलु तत्र अतेः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। अकृतपदे इति पञ्चमी इति सप्तमी विभक्तेः, सप्तमी वा नैव प्रथमाविभक्तेः द्विवचनान्तं, तदेव कथयति व्याख्याता अकृच्च पदञ्च अकृतपदे इति। न कृत् अकृत्, अकृत् च पदञ्च अकृतपदं। सम्यक्। तत्र उपसर्गात् स्वाङ्गं ध्रुवमपर्षु इत्यतः उपसर्गात् इत्यनुवर्तते। अन्तः इति अधिकारः अस्ति एव, आदिरुदात्तः इत्यतः उदात्तः इत्यनुवर्तते। उत्तरपदादिः इत्यतः उत्तरपदस्य इति च अनुवर्तते। सम्यक्। कः अर्थः व्याख्याता कथयति तदाह अकृदन्तं पदशब्दश्चेति मूले द्रष्टव्यम्। अतेः परम् अकृदन्तं पदशब्दश्च अन्तोदात्तः। पद इत्येतस्य स्वरूपग्रहणम् अत्र कर्तव्यम्। अत्यङ्कुशो नागः इत्युदाह्रियते। व्याख्याता कथयति अत्यङ्कुश इति अङ्कुशम् अतिक्रान्त इति विग्रहः। एवं खलु अङ्कुश इति शब्दः तदेव अतेः परम् अकृदन्तम् अकृदन्तवाचकः इति वा, तथा कथम्? अत्र वस्तुतः अङ्क इति धातोः उषच प्रत्ययः दृश्यते। अस्तु, तद् वस्तुतः अव्युत्पन्नम् अपि प्रातिपदिकं भवितुम् अर्हति अङ्कुश इति। व्युत्पत्तिपक्षे तु कृदन्तता स्यात् इति चिन्तयामः। एवं खलु। अतः अस्तु, नाम अव्युत्पत्तिपक्षाश्रयणं कृत्वा अङ्कुश इति अव्युत्पन्नश्चेत् कृदन्तता तस्य न भवति, कृदन्तता तस्य न भवति इति कृत्वा प्रकृते अति इत्येतस्मात् अङ्कुश इति शब्दः यः परतः वर्तते तस्य अन्तोदात्तता भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च भवति। सम्यक्। पदशब्दे परतः उच्यते किम्? अतिपदा गायत्री। एवं खलु पदमतिक्रान्ता इति विग्रहः। अत्रापि पदशब्दः परतः वर्तते इति कृत्वा अति एतस्मात् पदशब्दे परे उत्तरपदान्तोदात्तता भवति इति कृत्वा दकारात् परतः आकारः उदात्तः भवति। अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च भवति। अकृतपदे किम्? अधिकारः। परन्तु अत्र
पाठभेदः दृश्यते अतिकारक इति। अत एव तत्र व्याख्याता अपि अतिकारक इत्येव प्रत्युदाहरति। सम्यक्। तत्र आम् शोभनः कारकः इति कथयति। पूजार्थोऽयमिति इति एवं खलु। तर्हि प्रकृते किं भवति? अतिपूर्वकात् परतः कारक इति शब्दः यः वर्तते तस्य कृदन्तत्वं वर्तते। एवं खलु। अतः इति कारणात् अत्र समासान्तोदात्तस्वरः न भवति, अपि तु पूर्वपदप्रकृतिस्वरः एव भवति इति भावः। ततः शेषनिघातादिकं यथायथं द्रष्टव्यम्। अत्र वार्तिकम् अतेर्धातुलोपिति वाच्यम् इत्यस्ति। वार्तिकस्य अर्थः आदौ अवगन्तव्यः। अतेर्धातुलोपिति वाच्यम्। अति इत्येतस्मात् परतः यदि कश्चन धातुः प्रयुक्तः वर्तते तस्मिन् धातौ लुप्ते सत्येव अतेरकृत्पदे इत्येतस्य प्रवृत्तिरित्यर्थः। तर्हि अंकुश इत्यादौ धातुलोपः कथं जातः वर्तते इति यदि ज्ञायेत तर्हि विषयः सर्वोपि स्पष्टः भवति। शोभनः गार्ग्यः अतिगार्ग्यः इत्यत्र धातुलोपः कथं नास्ति इति च ज्ञास्यते। तत्र व्याख्याता कथयति अत्यङ्कुश आदौ अत्यङ्कुशादौ तत्र अत्यङ्कुशः इति अत्यङ्कुशो नागः इति पठितं खलु। कथयति अत्यङ्कुशादौ वृत्तिविषये अतिशब्दः अतिक्रान्तार्थवृत्तिरिति। क्रमेः अप्रयोगः एव धातुलोपः। नाम तत्र वस्तुतः विग्रहः कथं क्रियते? तत्र अंकुशम् अतिक्रान्तः विग्रहवेलायां, परन्तु वृत्तौ क्रमधातुना निष्पन्नः यः क्तान्तः शब्दः तस्य प्रयोगो भवति वा? न खलु। अतः तादृशः अप्रयोगः एव प्रकृते धातुलोपः इति विवक्षितः वर्तते। स च अत्यङ्कुश इत्यत्र जातः एव वर्तते, अतः उत्तरपदान्तोदात्तता भवति। एवं खलु। शोभनः गार्ग्यः अतिगार्ग्यः इत्यत्र तु तथा न भवति खलु। एवं खलु। तद् व्याख्याता कथयति अतिगार्ग्यति यथा न्यासे त्वत्रापि प्राप्नोति। यदि अतेरकृत्पदे इति उच्यते तर्हि तु अत्रापि उत्तरपदान्तोदात्तता प्राप्ता भवति। अत्रापि प्राप्नोति गार्ग्यशब्दस्य अकृदन्तत्वात्। तस्मात् अतिव्याप्तिपरिहारार्थम् अकृतपदे इति इत्येतद् अपनीय धातुलोप इति वक्तव्यम् इत्यर्थः। तेन अव्याप्तिः वा अतिव्याप्तिः वा परिहृता भवति इति भावः। इह च स्यात् इति कथयति। किम्? इह मा भूत् शोभनः गार्ग्यः अतिगार्ग्यः इह च स्यात् अतिक्रान्तः कारुम् अतिकारुकः। यतः अत्र धातुलोपः क्रम् इत्येतस्य लोपः जातः वर्तते। सम्यक्। अपि च अतिक्रान्तः कारुम् अतिकारुकः अस्य कृदन्तत्वमपि वर्तते एव। नैव सत्यं सत्यं। तथा न कारुशब्दात् कन् स्वार्थिकः भवति। अतः प्रकृते क्रम इति धातोः लोपः जातः अस्ति इति कृत्वा प्रकृते अपि भवति अन्तोदात्तता इत्येतदर्थम् अतेर्धातुलोपिति वाच्यमिति वक्तव्यम् इति भावः। न तु अतेरकृतपदे नाम अकृत्पदे इत्यस्य अपेक्षा नास्ति इति भावः। इति एतावान् विशेषः एतत् सूत्रगतः एतद्वार्तिकगतः च भवति। अग्रिमं सूत्रमधुना वयं पश्यामः। अग्रे सूत्रं भवति। व्याख्याता इङ्गितं करोति नेरनि नेरनिधाने इत्यस्ति। नेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अनिधाने इति सप्तमी विभक्तेः एकवचनान्तं भवति। न निधानम् अनिधानं तस्मिन्
अनिधाने सम्यक्। उपसर्गात् स्वाङ्गं ध्रुवमपर्षु इत्यतः उपसर्गात् इत्यनुवर्तते। उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते। अन्तः इति अधिकारः अत्र सम्बध्यते। आदुदात्तः इत्यतः उदात्तः इति च अपि सम्बध्यते। सम्यक्। ततः सूत्रस्य अर्थः द्रष्टव्यः। व्याख्यातादौ किं कथयति इति पश्यामः। नीशब्दात् उत्तरपदम् अन्तोदात्तं स्यात् अनिधाने अर्थे। तर्हि उत्तरपदं यत्किमपि भवितुमर्हति, एवं खलु। व्याख्याता कथयति, मूले कथयति निधानम् अप्रकाशता, ततः अन्यत् अनिधानं प्रकाशनम् इत्यर्थः। सम्यक्। निमूलं निर्गतं मूलम् अस्य, निर्गतं वा मूलं निर्मूलं। सम्यक्। अनिधानार्थः नाम अप्रकाशार्थः अत्र अस्ति इति कृत्वा नैव निधानम् अप्रकाशता, ततः अन्यत् अनिधानम्, अनिधानम् अर्थात् प्रकाशनम् इत्यर्थः। तर्हि निमूलम् इत्यत्र प्रकाशनार्थः गम्यमानः अस्ति इति अवगन्तव्यम्। अतः तद् व्याख्याता अग्रे कथयति। निमूलम् इत्यत्र किम् उक्तवान्? निर्गतं समूलं निर्गतं मूलम् अस्य, निर्गतं वा मूलं निर्मूलम्, एवं खलु। अतः प्रकृते नेरनिधाने इत्यनेन सूत्रेण उत्तरपदान्तोदात्तता भवति, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च जायते। अग्रे कथयति न्यक्षम्। अत्रापि तथैव, एवं खलु। नि अक्ष अनयोः समासः भवति। तत्र यण् भवति, न्यक्ष इति जायते। नेरनिधाने इत्यनेन उत्तरपदान्तोदात्तता भवति, अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च अवगन्तव्यः भवति। अत्रापि अनिधानार्थः गम्यमानः अस्ति। अनिधाने किं निहितो दण्डः निदण्डः। व्याख्याता कथयति निदण्ड इति निशब्दः निधानार्थे वर्तते। कथं पुनः निशब्दस्य अयमर्थः कथं पुनः निशब्दस्य अयमर्थः इति चेत् शृणु। नाम अनिधानार्थः कुतः? निधानार्थे एकत्र उच्यते, अनिधानार्थे कथम् इति चेत् प्रादयो हि वृत्तिविषये सक्रियं साधनम् आहुः। एवं खलु। शेखरस्य पङ्क्तिः एषा वर्तते। प्रादयो हि वृत्तिविषये सक्रियं साधनम् आहुः। नाम वृत्तिविषये एतेषां सक्रियत्वं स्वीक्रियते। नाम अर्थान्तरयुक्तानि इमानि भवन्ति, एते भवन्ति। तच्च प्रयोगम् अभिलक्ष्यैव निश्चेतव्यं स्यात् इति अहं चिन्तयामि सद्यः। समीचीनं। तर्हि निमूलं न्यक्षम् इत्यस्य कः अर्थः? नाम यस्य मूलम् अन्तः एव तत्र निलीनं भवति, बहिः प्रकाशितं न भवति अथवा बहिः न दृश्यते, तादृशं तद् निमूलम् इत्युच्यते। न्यक्षम् इत्यपि तथैव। नाम यस्य इन्द्रियविशेषः अन्तः एव निलीनः भवति, बहिः न दृश्यते, तद् न्यक्षम् इति एवं रीत्या, अथवा तादृशम् इन्द्रियं न्यक्षम् इति अपि वक्तुं शक्यते। एवं खलु। अनिधानम् उक्तं खलु। निधानं प्रकाशता, निधानम् अप्रकाशता, ततः अनिधानं प्रकाशनं। तर्हि मया विपरीतम् उक्तं। नाम यस्य मूलं बहिः दृश्यते तन्निमूलं, यत्र च इन्द्रियं बहिः दृश्यते तन्न्यक्षम् इति भावः। प्रकाशनम् अपेक्षितं खलु। तत्र निहितः दण्डः निदण्डः इत्यत्र तु अनिधानार्थः वर्तते खलु, निधानार्थः वर्तते खलु। अनिधानार्थः न गम्यते इति कृत्वा तत्र तत्र नाम अनिधाने अर्थे गम्यमाने एव उत्तरपदान्तोदात्तता भवति। निधानार्थे तु उत्तरपदान्तोदात्तता न भवति इति भावः। सा च निदण्डः इत्यत्र नास्ति इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं द्रष्टव्यम्। व्याख्याता तु अग्रेव विचारं कुर्वन् अस्ति समासान्तस्य अनित्यत्वात्। टच् अस्तु, भवतु। नाम अग्रिमसूत्रस्य आरम्भं कुर्मः। प्रतेरंश्वादयस्तत्पुरुषे। तत्र पदच्छेदः द्रष्टव्यः। प्रतेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति।
अंश्वादयः इति प्रथमाविभक्तेः एकवचनान्तं भवति। तत्पुरुषे इति सप्तमीविभक्तेः एकवचनान्तं भवति। अंशुः आदिः येषां ते अंश्वादयः एवं बहुव्रीहिः अत्र भवति। समीचीनं। ततः उपसर्गात् स्वाङ्गं ध्रुवपर्शौ इत्यतः उपसर्गादित्यनुवर्तते। उत्तरपदादिः इत्यतः उत्तरपदस्य इति अन्तः इति अधिक्रियते। आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते। सम्यक्। सूत्रस्य अर्थः द्रष्टव्यः। प्रतेः परे अंश्वादयः अन्तोदात्ताः भवन्ति इति। तर्हि अंश्वादिगणे के शब्दाः सन्ति इति द्रष्टव्यम्। अंशु, नभ, राजन्, उष्ट्रा, खेटक, आर्द्रा, श्रवण, कृत्तिका, पुरा, अर्धपुरा इत्यपि पाठभेदः दृश्यते। एते अंश्वादिषु भवन्ति। सम्यक्। तर्हि उदाहरणं द्रष्टव्यं। प्रतिगतोंशुः प्रत्यंशुः इत्यस्ति। यत्र प्रति अंशु अत्र तत्पुरुषः तु अस्ति एव। तत्पुरुषः अपेक्षितश्चापि तदा एव अस्य सूत्रस्य वृत्तिः भवति। अतः कारणात् प्रकृते तत्र समासान्तोदात्तस्वरः अत्र भवति। सम्यक्। शकारात् परतः उकारः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जमिति तत्र शेषनिघातः। प्रतिगतः जनः प्रतिजनः, प्रतिगतः राजा प्रतिराजा। प्रतिजनः इत्यत्र न इत्यत्र विद्यमानः अकारः, प्रतिराजा इत्यत्र जा इत्यत्र विद्यमानः आकारः च उदात्तः भवति प्रकृतसूत्रेण, नाम अन्तोदात्तता भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः च अवगन्तव्यः। अग्रे कथयति समासान्तस्य अनित्यत्वां टच् इति। समासान्तस्य च अनित्यत्वम् अस्माभिः पूर्वं प्रतिपादितमेव अस्ति। व्याख्याता कथयति समासान्तस्य अनित्यत्वादिति इह राजन् शब्दस्य पाठ एव ज्ञापयति समासान्ताः अनित्याः इति। राजन् शब्दः गणे पठितः इति कारणात्। अन्यथा राजाः सखिभ्यश्चिति टचश्चित्वादेव सिद्धं स्यात्। टचः चित्वात् चितः इति सूत्रेण अन्तोदात्तता सिद्धः स्यात्। अतः राजन् शब्दः व्यर्थः खलु स्यात्। अतः समासान्ताः अनित्याः इत्यत्र इदमपि द्वितीयं कारणमेकं लब्धम्। सम्यक्। अग्रे किं कथयति सोरव कुत्र अस्ति महोदय? एतत् अग्रिमात् अग्रिमं सूत्रमेव पश्यन्नस्ति व्याख्याता। अस्माकं सविधे तु सूत्रमग्रिमं वर्तते, तत् पठनीयम्। उपाद्यजजिनमगौरादिभ्यः इत्यस्ति। पदच्छेदः द्रष्टव्यः। तत्र उपातु इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। द्व्यच् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। द्वितीयम् इदं पदं। तृतीयम् अजिनं प्रथमाविभक्तेः एकवचनान्तं भवति। अगौरादयः इति प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। द्वौ अचौ यस्मिन् सः द्व्यच् गौरः आदिः येषां ते गौरादयः न गौरादयः अगौरादयः। सम्यक्। गतं यत् सूत्रं किं तत्र प्रतेरंश्वादयस्तत्पुरुषे इत्यतः तत्पुरुषे इत्यनुवर्तते। अपि च उपसर्गात् स्वाङ्गं ध्रुवपर्शु इत्यतः उपसर्गात् इति च अनुवर्तते। समीचीनं। ततः अपि च उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते। अन्तः इति अधिकारः अत्र अनुवर्तते। आदिरुदात्तः इत्यतः उदात्तः इति च प्रकृते लभ्यते। समीचीनम्। इति अस्ति अत्र विशेषः। सूत्रार्थः द्रष्टव्यः। मूले उच्यमानः वर्तते सूत्रार्थः। उपात् परं यत् द्व्यच्कम् अजिनं चान्तो द्व्यच्कम् अजिनञ्च उदात्तं तत्पुरुषे गौरादीन् वर्जयित्वा। नाम उप इत्येतस्मात् परतः द्व्यच्कः शब्दः अपेक्षितः अथवा अजिनशब्दः अपेक्षितः, किञ्च गौरादिगणपठितः सः शब्दः न स्यात्। तत्र
समासान्तोदात्तता क्षन्तव्यः उत्तरपदान्तोदात्तता भवति इति भावः। गणः द्विधा पठ्यते। एकः तु अत्र, एवं खलु, एकः षिद्गौरादिभ्यश्च इत्यत्र, तस्य विषयः नास्ति अत्र भिन्नः गणः। गौर, तैष, तैल, लेट, लोट, जिह्वा, कृष्णा, कन्या, गुध, कल्या, पाद, एते शब्दाः तत्र गणे दृश्यन्ते। तेन भवेयुः, एवं खलु। आम्, ते च सर्वेपि द्व्यच्काः एवम् उदाहरणानि पश्यामः। उपदेवः, उपेन्द्रः, उभयत्रापि परतः द्व्यच्कः शब्दः वर्तते। देव इत्यपि द्व्यच्कः, इन्द्र इत्यपि द्व्यच्कः। उपाजिन इत्यत्र उप इत्यस्मात् परतः अजिन इति अस्ति एव। अतः त्रिषु अपि उदाहरणेषु क्रमशः उपदेव इत्यत्र व इत्यत्र विद्यमानः अकारः, उपेन्द्र इत्यत्र इन्द्र इत्यत्र विद्यमानः अकारः, उपाजिन इत्यत्र न इत्यत्र विद्यमानः च यः अकारः वर्तते सः उदात्तः भवति। ततश्च षिद्गौरादिभ्यश्च इत्यनेन अन्तो एतद् क्षन्तव्यः। किं तद् अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः च भवति इति भावः। अग्रे पृच्छति अगौरादयः किम् उपगौरः उपतैषः। गौरशब्दः तैषशब्दः अधुनैव गणपाठः कृतः खलु। अतः अत्र उत्तरपदान्तोदात्तता न भवति, परन्तु पूर्वपदप्रकृतिस्वरः एव भवति इति भावः। तत्पुरुषे किम् उपगतः सोमः अस्य इति उपसोमः। अत्र बहुव्रीहिः अस्ति, अतः उत्तरपदान्तोदात्तता न भवति, परन्तु पूर्वपदप्रकृतिस्वरः एव बहुव्रीह्यः प्रकृत्या पूर्वपदमित्यनेन पूर्वपदप्रकृतिस्वरः एव भवति। उप इति च आद्युदात्ततां भजते। उपसर्गश्चाभिवर्चम् इति च अस्माभिः पठितमेव अस्ति सम्यक् इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति सोरव। मूले पश्यामश्चेत् सूत्रं वर्तते सोरवक्षेपणे। सोः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। अवक्षेपणे इति तु सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र प्रतेरंश्वादैस्तत्पुरुषे इत्यतः तत्पुरुषे इत्यनुवर्तते। अपि च उपसर्गात् स्वाङ्गं ध्रुवमपर्शु, एवं खलु, इत्यतः तत्र उपसर्गात् इत्यपि अनुवर्तते। ततः उत्तरपदस्य नाम उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते। अन्तः इति अधिकारः, आदुरुदात्तः इत्यतः उदात्तः इति च अधिकारः अत्र सम्पद्यते। सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति सोः उत्तरपदम् अवक्षेपणे इत्युक्तं खलु। सोः उत्तरपदं निन्दायाम् अवक्षेपणस्य कः अर्थः? निन्दा, एवं खलु। निन्दायाम् अन्तोदात्तं स्यात् तत्पुरुषे, एवं खलु इत्यस्ति। अतः उदाहरणमत्र द्रष्टव्यम्। सुप्रत्यवसितः, सुरत्र पूजायामेव वाक्यार्थस्तत्र निन्दा इति। व्याख्याता कथयति सुः पूजायाम् इति कर्मप्रवचनीयस्य सोः स्वतिपूजायामिति समासः। तेन सुप्रत्यवसिते थाथादिविधिर्न शङ्कनीयः। अग्रे कथयति ननु यदि सुशब्दोऽत्र पूजायां वर्तते कथं तर्हि क्षेपो गम्यते इत्याह वाक्यार्थस्थिति। मूले उक्तं खलु वाक्यार्थस्तु वाक्यार्थस्तत्र निन्दा असूया तथा विधाना, असूयया तथा विधाना। कथमित्याह असूयया इति नाम असूयाप्रसङ्गः वर्तते। यस्त्वनर्थे उपस्थिते सुखायमानः आस्ते तं प्रत्येवम् उक्ते क्षेपः गम्यते इति भावः। नाम अनर्थः उपस्थितः वर्तते, अनिष्टं जातं कुले, तथापि तत्र सुखेनासि। अतः तथा असूयया तत्र उच्यमानं वर्तते सुप्रत्यवस्थितः सुप्रत्यवसितः प्रति अव पूर्वकात् तस्य धातोः क्तप्रत्यये सति प्रत्यवसितः इति रूपं सिद्धं भवेत्। अथवा एवमेव स्यात्। अतः सोरवक्षेपणे इत्यनेन तदेव सोः उत्तरपदं प्रकृते किं वर्तते? प्रत्यवसित इति वर्तते। तस्य अन्तोदात्तता भवति। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति।
अग्रे कथयति सोः किं कुब्राह्मणः सु इत्येतस्मात् परतः नास्ति उत्तरपदम् अतः प्रकृते पूर्वपदप्रकृतिस्वरः एव भवति इति भावः अवक्षेपणे किं सुवृषणं प्रकृते अवक्षेपार्थः गम्यमानः नास्ति यथार्थता एव उच्यमानः वर्तते अतः प्रकृते उत्तरपदान्तोदात्तता न भवति परन्तु पूर्वपदप्रकृतिस्वरः एव भवति इति भावः सम्यक् इति एतावान् विशेषः प्रकृते सूत्रे भवति अग्रिमं सूत्रं पठामः विभाषा इङ्गितं करोति व्याख्याता इङ्गितं करोति विभाषोत् मूले पश्यामश्चेत् विभाषोत् पुच्छे इत्यस्ति अग्रे कथयति तत्पुरुषे नाम तत्पुरुषे इति अनुवर्तते इति भावः विभाषा इति प्रथमं पदं भवति उत्पुच्छे विभाषोत्पुच्छे उत्पुच्छे इति सप्तमी विभक्तेः एकवचनान्तं भवति प्रतेरनुष्वादयस्तत्पुरुषे इत्यतः तत्पुरुषे इत्यनुवर्तते अन्तः इति अधिकारः अत्र सम्पद्यते उत्तरपदस्य इति उत्तरपदादिः इत्यतः लभ्यते उदात्तः इति आदिरुदात्तः इत्यतः लभ्यते एवं खलु अपि च तत्र उपसर्गात् स्वाङ्गं ध्रुवमपरशु इत्यतः उपसर्गादित्यपि स्वीकर्तुं शक्यते यतः प्रकृते उत् इति उपसर्गः अपेक्षितः एव अस्ति यद्यपि न क्रियते चेदपि चिन्ता नास्ति यतः उत् इत्येतस्य तु उपसर्गत्वम् अस्त्येव प्रादित्वं वा अस्त्येव एवं खलु कः अर्थः मूले कथयति व्याख्याता कथयति व्याख्यायाम् उच्छब्दात् परः पुच्छशब्दः अन्तोदात्तो वा स्यात् तत्पुरुषे एवम् अतः उपसर्गात् इत्यस्य प्रयोजनमत्र अनुवृत्त्या नास्ति अस्तु उत्क्रान्तः पुच्छात् उत्पुच्छः अतः प्रकृते उत्तरपदान्तोदात्तता भवति नाम पुच्छ इत्यत्र छ इत्यत्र विद्यमानः अकारः सः अकारः अत्र उदात्तः भवति अतः ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः च जायते अग्रे उच्यते सेयम् उभयत्र विभाषेति मूले द्रष्टव्यं किं यदा तु उत्पुच्छम् उदस्यति इत्येतस्मिन् अर्थे उत्पुच्छयते एरच नाम अत्र उदुपुच्छि इति पुच्छभाण्डचीवराण्णिङ् इति सूत्रं पूर्वं पठितं खलु णिङ् भवति उत्पुच्छि इति धातुः साध्यते सनाद्यन्ताधातवः इत्यनेन तथा एरच् इत्यनेन अच् भवति अजन्तता यदा लभ्यते तदा थाथादिस्वरः थाथ घञ् ताज् वितर्काणाम् इति पूर्वं सम्यक् पठितमस्ति खलु तत् कथयति एरच् नाम एरजन्तः यदा उत्पुच्छति शब्दः साध्यते उत्पुच्छम् उदस्यति इत्येतस्मिन् अर्थे तदा उत्पुच्छस्तदा थाधादिस्वरेण नित्यमन्तोदात्तत्वे प्राप्ते विकल्पोऽयम् अतः विकल्पार्थम् इदं विभाषोत्पुच्छे इति भवति अन्तोदात्तता विकल्पेन भवति पक्षे पूर्वपदप्रकृतिस्वरः भवति सेयम् उभयत्र विभाषा नाम उभयत्र विभाषा सा एषा वर्तते इति भावः व्याख्याता अत्र किं कथयति पश्यामः आद्यायां तु व्युत्पत्तौ अव्ययपूर्वपदप्रकृतिस्वरेण बाधितत्वात् समासस्य अन्तोदात्तत्वम् अप्राप्तं द्वितीयायां तु व्युत्पत्तौ आद्या व्युत्पत्तिः का उत्क्रान्तः पुच्छः उत्पुच्छः द्वितीया व्युत्पत्तिः का पुच्छम् उदस्यति इति उत्पुच्छः कथयति द्वितीयायां तु व्युत्पत्तौ थाथादिस्वरेण नित्यम् अन्तोदात्तत्वं प्राप्तम् इति कृत्वा उभयत्र विभाषा एषा वर्तते इति भावः सम्यक् अग्रे प्रत्युदाहरणं पृच्छति तत्पुरुषे किं नाम तत्पुरुषे एव एषा व्यवस्था उदस्तं पुच्छन् येन सः उत्पुच्छः इत्यस्ति सम्यक् अत्र बहुव्रीहिः वर्तते इति कृत्वा समासान्तोदात्तता न भवति परन्तु पूर्वपदप्रकृतिस्वरः एव भवति इति भावः ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातादिकं यथा यथम् अत्र अस्माभिः अवगन्तव्यं भवति समीचीनम् इति एतावान् विशेषः तत्र विभाषोत्पुच्छे इति उभयत्र विभाषागतः भवति अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च समासस्वरप्रकरणस्यास्य अस्माकं क्रमे 26 एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।